Pranams. Namaste, everyone. A warm welcome to this session of Sri Lalita Sahasranama Stotram chanting. Let us start with Guru Vandanam. Gurureva gatir gurumeva bhaje gurunaiva sahasmi namo gurave na guroh paramam shishurasmi guroh मतिरस्ति गुरौ मम पाहि गुरो. ध्यानम्. सिन्दूरारुणविग्रहान् त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहाम् पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणान् ध्यायेत् परामम्बिकाम्. अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानी. ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेमपद्मां वराङ्गीम् सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीम् सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहसिते क्षणां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीमरुणमाल्य भूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम्. श्रीमात्रे नमः. श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला. We had completed the revision till 90th verse, if I'm right. So let us continue from there. I will chant once and the panelists will chant after me. So the first half of the class, we will do this revision. Second half of the class, I will be teaching the new verses. I request the panelists to repeat once after me. तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सीममहिमा नित्ययौवना मदशालिनी. तत्त्वासना तत्त्वमयी. पञ्चकोशान्तरस्थिता निस्सीममहिमा नित्ययौवना मदशालिनी। मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया। मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता। कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः शान्तिः स्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः शान्तिः स्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी सुभ्रूशोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी। सुमुखी नलिनी शुभ्रूः शोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वदनैकसमन्विता। विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वदनैकसमन्विता। पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी अमृतादिमहाशक्तिसंवृता डाकिनीश्वरी। पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी। अमृतादिमहाशक्तिसंवृता डाकिनीश्वरी। अनाहताब्जनिलया श्यामा भावदनत्वया दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता। अनाहताब्जनिलया श्यामा भावदनद्वया दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता। कालरात्र्यादिशक्त्यौघवृता स्निग्धौदनप्रिया महावीरेन्द्रवरदा राकिण्यम्बा स्वरूपिणी। कालरात्र्यादिशक्त्योघवृता स्निग्धौदनप्रिया महावीरेन्द्रवरदा राकिण्यम्बा स्वरूपिणी। मणिपूराब्जनिलया वदनत्रयसंयुता वज्रादिकायुधोपेता डामर्यादिभिरावृता। मणिपूराब्जनिलया वदनत्रयसंयुता वज्रादिकायुधोपेता डामर्यादिभिरावृता। रक्तवर्णा मांसनिष्ठा गुडान्नप्रीतमानसा समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी। रक्तवर्णा मांसनिष्ठा गुडान्नप्रीतमानसा समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी। स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा शूलाद्यायुधसम्पन्ना पीतवर्णातिगर्विता। स्वाष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा शूलाद्यायुधसम्पन्ना पीतवर्णातिगर्विता। मेदोनिष्ठा मधुप्रीता बन्धिन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनी रूपधारिणी। मेदोनिष्ठा मधुप्रीता बन्धिन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनी रूपधारिणी। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थिसंस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थि संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता। Try once again. मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थि संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता। मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी। आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रान्नैकरसिका हाकिनी रूपधारिणी। मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रान्नैकरसिका हाकिनी रूपधारिणी। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा। सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा। पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बन्धुरालका। पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बन्धुरालका। विमर्शरूपिणी विद्या वियदादिजगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। विमर्शरूपिणी विद्या वियदादिजगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता। ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी. नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी। पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसामत्ता मातृका वर्णरूपिणी. पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसामत्ता मातृका वर्णरूपिणी। महाकैलासनिलया मृणालमृदुदोर्लता महनीया दयामूर्तिर्महासाम्राज्य शालिनी. महाकैलासनिलया मृणालमृदुदोर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी। आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका. आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका। कटाक्षकिङ्करीभूतकमलाकोटिसेविता शिरस्थिता चन्द्रनिभा भालस्थेन्द्रधनुः प्रभा. कटाक्षकिङ्करीभूतकमलाकोटिसेविता शिरस्थिता चन्द्रनिभा भालस्थेन्द्रधनुः प्रभा। हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी. हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः. दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः। देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता. देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता। कलात्मिका कलानाथा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता। कलात्मिका कलानाथा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता। आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा। आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा। क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजगद्वन्द्या क्षम्यताम् त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। Okay, so now let us learn the new verses. So we have completed the revision till verse number 125. Let us learn the new verses from 151 onwards. Next class, we'll again continue with the revision from 126, that is 126th verse. Let me read out the verse first. Satyajnanananda Samarasya Parayana Kapardini Kalamala Kamadhuk Kamarupini. In Kamadhuk, Dha is Mahaprana. Satyajnanananda Rupa सत्यज्ञानानन्दरूपा सत्यज्ञानानन्दरूपा Samarasya Parayana सामरस्य परायणा सामरस्य परायणा। Satyajnanananda Rupa Samarasya Parayana सत्यज्ञानानन्दरूपा सामरस्य परायणा सत्यज्ञानानन्दरूपा सामरस्य परायणा। Kapardini Kalamala Kapardini Kalamala Kapardini Kalamala Kamadhuk Kamarupini Kamadhuk Kamarupini Kamadhuk Kamarupini. Kapardini Kalamala Kamadhuk Kamarupini. Kapardini Kalamala Kamadhuk Kamarupini Kapardini Kalamala Kamadhuk Kamarupini. Satyajnanananda Rupa Samarasya Parayana Kapardini Kalamala Kamadhuk Kamarupini. सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामधुक् कामरूपिणी। सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामधुक् कामरूपिणी। Uttamam. Verse number 152. Kalanidhihi. Dha is Mahaprana. And then we have Visarga. And immediately after Visarga, we have the letter, the Vyanjana Akshara, Vargiya Vyanjana, Ka, right? So in this case, we know that it is the chanting, the pronunciation is different. Kalanidih Kavya Kala. Whenever there is Ka or Kha, and then we have the Visarga before that, then Kalanidih Kavya Kala. So the pronunciation is different. We do not chant the complete Visarga here. Rasagnya Rasashevadhihi. Dha is Mahaprana. Pushta Sha Pushta Puratana Pujya Pushkara Pushkarekshana. Kalanidih Kavya Kala Rasagnya Rasashevadhihi Pushta Puratana Pujya Pushkara Pushkarekshana. Kalanidih Kavya Kala. कलानिधिः काव्यकला कलानिधिः काव्यकला Rasagnya Rasashevadhihi. रसज्ञा रसशेवधिः रसज्ञा रसशेवधिः Kalanidih Kavya Kala Rasagnya Rasashevadhihi. कलानिधिः काव्यकला रसज्ञा रसशेवधिः कलानिधिः काव्यकला रसज्ञा रसशेवधिः। Pushta Puratana Pujya पुष्टा पुरातना पूज्या पुष्टा पुरातना पूज्या Pushkara Pushkarekshana. Pushkara पुष्करेक्षणा पुष्करा पुष्करेक्षणा Pushta Puratana Pujya Pushkara Pushkarekshana. पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। Kalanidih Kavya Kala Rasagnya Rasashevadhihi Pushta Puratana Pujya Pushkara Pushkarekshana. कलानिधिः काव्यकला रसज्ञा रसशेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा कलानिधिः काव्यकला रसज्ञा रसशेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। Paranjyoti. Oh, okay. Let me just read out the verse first, then I will teach. Paranjyotihi. So we have Paranjyotihi. Visarga and then pa. Paranjyotih Parandhama. Dha is Mahaprana. So please listen to this carefully. Paranjyotih Parandhama. Paramanuhu Paratpara if we split. But since we have pa here after the Visarga, so this will become Paramanu Paratpara Pashahasta Pashahantri Paramantra Vibhedini. Bha is Mahaprana. Paranjyotih Parandhama Paramanu Paratpara Pashahasta Pashahantri Paramantra Vibhedini. Paranjyotih Parandhama. परं ज्योतिः परं धाम। परं ज्योतिः परं धाम। Paramanuh Paratpara. परमाणुः परात्परा। परमाणुः परात्परा। Paranjyotih Parandhama Paramanuh Paratpara. परं ज्योतिः परं धाम। परमाणुः परात्परा। परं ज्योतिः परं धाम। परमाणुः परात्परा। Pashahasta Pashahantri Paramantra Vibhedini. पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। Pashahasta Pashahantri Paramantra Vibhedini. पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। Paranjyotih Parandhama Paramanuh Paratpara Pashahasta Pashahantri Paramantra Vibhedini. परं ज्योतिः परं धाम। परमाणुः परात्परा। पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। परं ज्योतिः परं धाम। परमाणुः परात्परा। पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। Uttamam. Murta, Murta, Nitya Tripta. Murta, Amurta. So Murta, Murta, Nitya Tripta. Munimanasa Hamsika. Satyavrata. Satyarupa. Sarvantaryamini Sati. Murta, Murta, Nitya Tripta. Munimanasa Hamsika. Satyavrata. Satyarupa. Sarvantaryamini Sati. Murta, Murta, Nitya Tripta. मूर्ता मूर्ता नित्यतृप्ता। मूर्ता मूर्ता नित्यतृप्ता। Munimanasa Hamsika. मुनिमानसहंसिका। मुनिमानसहंसिका। Murta, Murta, Nitya Tripta. Munimanasa Hamsika. मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा। सत्यव्रता सत्यरूपा। सत्यव्रता सत्यरूपा। सर्वान्तर्यामिनी सती। सर्वान्तर्यामिनी सती। सर्वान्तर्यामिनी सती। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। Let's move to the new verse. Brahmani Brahmajanani Bahurupa Budhachita Dha Mahaprana Prasavitri Prachandagnya Pratishtha Sh and Tha Pratishtha Prakatakritihi. Brahmani Brahmajanani Bahurupa Budharchita Prasavitri Prachandagnya Pratishtha Prakatakritihi. Brahmani Brahmajanani. Brahmani Brahmajanani. Brahmani Brahmajanani. Bahurupa Budharchita. Bahurupa Budharchita. Bahurupa Budharchita. Brahmani Brahmajanani Bahurupa Budharchita. Brahmani Brahmajanani Bahurupa Budharchita. Brahmani Brahmajanani Bahurupa Budharchita. Prasavitri Prachandagnya. Prasavitri Prachandagnya. Prasavitri Prachandagnya. Pratishtha Prakatakritihi. Pratishtha Prakatakritihi. Pratishtha Prakatakritihi. Prasavitri Prachandagnya Pratishtha Prakatakritihi. Prasavitri Prachandagnya. प्रतिष्ठा प्रकटाकृतिः प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। Uttamam. I request the attendees to raise hands for chanting practice. Nandini Bhagini, 151, verse number 151. सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामधुक् कामरूपिणी। धन्यवादाः। Ritu Saha, कलानिधिः काव्यकला रसज्ञा रससेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। धन्यवादाः। Shivakumaran, परञ्ज्योतिः परं धाम परमाणुः परात्परा पाशहस्था पाशहन्त्री परमन्त्रबिभेदिनी। Ravindra Vankade Mahodaya, मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। I will chant once. Could you repeat, Mahodaya? Please focus on the second word in the first line and also in the second line, the complete line. Murta, Murta, Nitya Trupta. मूर्ता मूर्ता Others, please be on mute. Go ahead, Mr. Go ahead. मूर्ता मूर्ता नित्यतृप्ता Munimanasaham-sika. मुनिमानसहंसिका Hamsika. Hansika Very good. Satyavrata. Satyavrata Satyavrata Satyarupa. Satyavrata Satyarupa. Very good. Sarvantaryamini Sati. सर्वान्तर्यामिनी सती। धन्यवादः। Dharani 155. ब्रह्माणि ब्रह्मजननी बहुरूपा बुधाचिता प्रसवित्री प्रसण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। Bhagini, I'll chant the second line once. Please repeat after Yes, ma'am. me. Prasavitri प्रसवित्री Prachandagnya. प्रचण्डाज्ञा प्रचण्डाज्ञा। प्रचण्डाज्ञा। प्रतिष्ठा। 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 Tha is Mahaprana. प्रकटाकृतिः। प्रकटाकृतिः। धन्यवादः। धन्यवाद मैम। सीता लक्ष्मी। Yeah. 151. सत्यज्ञानानन्तरूपा सामरस्य परायणा कबर्दिनी कलामाला Go ahead, Prabhu. कबर्दिनी कलामाला कामधुक् कामरूपिणी। Can you chant the second line, first part, that is the third padam, Kapardini onwards? कबर्दिनी कलामाला कामधुक् कामरूपिणी। Yeah, I will chant once. Request you to repeat after me. Kapardini Kalamala. कबर्दिनी Hold on. कलामा। Okay, you know, when you say Parvati, how do you say? Can you chant Parvati? Say Parvati. Parvati. Yeah, very good. So same pa is used here. Okay. Kapardini. कपर्दिनी Very good. कलामाला। Uttamam. That's it. Dhanyavadah. Thank you ma'am. Ramaswamy Mahodaya. Kalanidhi काव्यकला रसज्ञा रसशोवतिः पुष्टा पुराधना पूज्या पुष्करा पुष्करेक्षणा। First line, would you like to chant again, Mahodaya? Kalanidhi. Kalanidhi काव्यकला रसज्ञा रसशेवधिः। Second line also again. Go ahead. Okay. पुष्टा पुराधना पूज्या पुष्करा पुष्करेक्षणा। Okay, only this word Puratana, this ta is not heard very clearly. Okay. Puratana ta. पुरातना, okay. Correct. Okay. धन्यवादः महोदय। Thank you. धन्यवादः। कविता कुमारी रामभट्ला परंज्योति। परं ज्योतिः परं धाम परमाणुः परात्परा पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। उत्तमं, धन्यवादाः। रेखा नरेन्द्र कुमार 154. नमस्कार मैम। नमस्ते। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। उत्तमं। मेघा भमारे। राम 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 मैडम। राम राम राम। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्रतिष्ठा। प्रतिष्ठा प्रकटाकृतिः। धन्यवादाः। Let us stop here today. Let us do the Mangalam. सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते. Pranams to everyone. Dhanyavadaha for joining. Punarmilamaha. Thank you, madam.